श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तरगतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये श्रीरामचरिते हनुमद्दर्शनं नाम पञ्चमोऽध्यायः। इत्थं विश्वेश्वरेऽस्मिन्निखिलगदवस्थाप्य सीतासहाये भूमिष्ठे सर्वलोकास्तुतुषुरनुदिनं वृद्धभक्त्या नितान्तम्। राजा राज्याभिषेके प्रकृतिजनवचो मानयन्नात्मनोऽर्थ्यं दध्रे तन्मन्थरायाः श्रुतिपथमगमद्भूमिगाया अलक्ष्म्याः पूर्वं क्षीराब्धिजाता कथमपि तपसैवाप्सरस्त्वं प्रयाता तान्नेतुं तत्तमोद्धं कमलजनिरुवाचाशु रामाभिषेकम्। भूत्वा दासी विलुम्पस्वगतिमपि ततः कर्मणा प्राप्स्यसे त्वं सेत्युक्ता मन्थरासीत्तदनुकृतवतीत्येव चैचत्कुकर्म। तद्वाक्यात् कैकयी सा पतिगवरबलादाजहारैव राज्यं रामस्तद्गौरवेण त्रिदशमुनिकृतेरण्यमेवाविवेश। सीतायुक्तोऽनुजेन प्रतिदिनसुविवृद्धोरुभक्त्या समेतः संस्थाप्याशेषजन्तून् स्वविरहजशुचा त्यक्तसर्वेषणार्थान् वृक्षान् पक्षीभकीटान् पितरमथ सखीन् मातृपूर्वान् विसृज्य प्रोत्थां गङ्गां स्वपादाद्धर इव च गुहेनार्चितः सोऽथ तीर्त्वा। देवार्च्यस्यापि पुत्रादृशिगणसहितात् प्राप्य पूजां प्रयातः शैलेशं चित्रकूटं कतिपयदिवसान्यत्र मोदन्नुवास। एतस्मिन्नेव काले दशरथनृपतिः स्वर्गतोऽभूत्। वियोगाद्रामस्यैवाथ पुत्रौ विधिसुतसहितौ मन्त्रिभिः केकयेभ्यः आनीतौ तस्य कृत्वा श्रुतिगणविहितप्रेतकार्याणि सद्यः शोचन्तौ राममार्गं पुरजनसहितौ जग्मतुर्मातृभिश्च। धिक्कुर्वन्तौ नितान्तं सकलदुरितगां मन्थरां कैकयीं च प्राप्तौ रामस्य पादौ मुनिगणसहितौ तत्र चोवाच नत्वा रामं राजीवनेत्रं भरतह्य पुनः प्रीतयेऽस्माकमीश प्राप्याशु स्वामयोध्यामवरजसहितः पालयेमान् धरित्रीम्। इत्युक्तः कर्तुमीशः सकलसुरगणाप्यायनम्। रामदेवः सत्यां कर्तुं च वाणीमवददतितरान्नेति सद्भक्तिनम्रम्। भूयो भूयोऽर्थयन्तं द्विगुणितशरदां सप्तके त्वभ्यतीते कर्तैतत्ते वचोऽहं सुदृढमृतमिदं मे वचो नात्र शङ्का। श्रुत्वैतद्रामवाक्यं हुतभुजिपतने सप्रतिज्ञां च कृत्वा रामोक्तस्यान्यथात्वे न तु पुरमभिवेक्ष्येऽहमित्येव तावत् कृत्वान्यां सप्रतिज्ञामवसदथ बहिर्ग्रामके नन्दिनां निःश्रीषस्यैवास्य कृत्वा शिरसि परमकं पौरटं पादपीठम्। समस्तपौरानुगतेऽनुजे गते स चित्रकूटे भगवानुवासः। अथा जगामेन्द्रसुतोऽपि वायसो महासुरेणात्मगतेन चोदितः। स चासुरावेशवशाद्रमास्तने यदा व्यधात्तुण्डमथाभिवीक्षितः जनार्दनेनाशुतृणे प्रयोजिते चचारतेन ज्वलतानुयातः। स्वयंभुशर्वेन्द्रमुखान् सुरेश्वराञ्जिजीविषुस्ताञ्छरणं गतोऽपि बहिष्कृतस्तैर्हरिभक्तिभावतो ह्यलङ्घ्य शक्त्या परमस्य चाक्षमैः। पुनः प्रयातः शरणं रघूत्तमं विसर्जितस्तेन निहत्य चासुरम्। तदक्षिगं साक्षिकमप्यवध्यं प्रसादतश्चन्द्रविभूषणस्य। स वायसा नाम सुरोऽखिलानां वरादुमेशस्य बभूव चाक्षिगः। निपातितोऽसौ सह वायसाक्षिभिस्तृणेन रामस्य बभूव भस्मसात्। ददुर्हि तस्मै विवरं बलार्थिनो यद्वायसास्तेन तदक्षिपातनम्। कृतं रमेशेन तदेकनेत्रा बभूवुरन्येऽपि च वायसास्तदा।
भविष्यतामप्यथ यावदेव द्विनेत्रता काककुलोद्भवानां तावत्तदक्ष्यस्य कुरङ्गनां न शिवेन दत्तन्दिति जस्य चाक्षयम् अतः पुनर्भावममुष्य हिन्वन् भविष्यतश्चैकदृशश्चकार स वायसान् राघव आदिपूरुषस्ततो यौ शक्रसुतस्तदाज्ञया रामोऽथ दण्डकवनं मुनिवर्यनीतो लोकाननेकश उदारबलैर्निरस्तान् श्रुत्वा खरप्रभृतिभिर्वरतो हरस्य सर्वैरवध्यतनुभिः प्रययौ स भार्यः आसीच्च तत्र शरभङ्ग इति स्म जीर्णो लोकं हरेर्जिगमिषुर्मुनिरुग्रतेजाः तेनादरोपहृतसार्घ्यसपर्यया स प्रीतो ददौ निजपदं परमं रमेशः धर्मो यतोऽस्य वनगस्य नितान्तशक्तिः ह्रासे स्वधर्मकरणस्य हुताशनादौ देहात्ययः स तत एव तनुन्निजाग्नौ सन्त्यज्य रामपुरतः प्रययौ रमेशम् रामोऽपि तत्र ददृशे धनदस्य शापाद् गन्धर्वमुर्वशिरते रथयातु धानीं प्राप्तं दशां सपदितुं वरुणामधेयन्नाम्ना विराधमपि शर्ववरादवध्यम् भङ्क्त्वास्य बाहुयुगलं विलगञ्चकार सम्मानयन् वचनमम्बुजजन्मनोऽसौ प्रादाच्च तस्य सुगतिं निजगायकस्य भक्षार्थमंसकमितोऽपि सहानुजेन प्रीतिं विधित्सुरगमद्भवनं निजस्य कुम्भोद्भवस्य परमादरतो मुना च सम्पूजितो धनुरनेन गृहीतमिन्द्राच्छार्ङ्गं तदादिपुरुषो निजमाजहार आत्मार्थमेव हि पुरा हरिणा प्रदत्तमिन्द्रे तदिन्द्र उत रामकरार्थमेव प्रादादगस्त्यमुनये तदवाप्य रामो रक्षन् ऋषीन् वसदेव सदण्डकेषु काले तदैव खरदूषणयोर्बलेन रक्षस्वसा पतिनिमार्गणतत्परासीत् व्यापादिते निजपतौ हि दशाननेन प्रामादिकेन विधिनाभिससार रामम् सानुज्ञयैव रजनीचरभर्तुरुग्रा भ्रातृद्वयेन सहिता वनमावसन्ति रामं समेत्य भव मे पतिरित्यवोचद्भानुं यथा तम उपेत्य सुयोगकामम् तान् तत्र हास्यकथया जनकासुताग्रे दच्छानुजम्म इह नेति वचः स उक्त्वा तेनैव दुष्टचरितां हि विकर्णनासाञ्चक्रे समस्तरजनीचरनाशहेतोः तत्प्रेरितान् सपदि भीमबलात् प्रयातांस्तस्याः खरत्रिशिरदूषणमुख्यबन्धून् जघ्ने चतुर्दशसहस्रमवारणीयकोदण्डपाणिरखिलस्य सुखं विधातुम् दत्ते भये रघुवरेण महामुनीनां दत्ते भये च रजनीचरमण्डलस्य रक्षः पतिः स्वसृमुखादविकम्पनाच्च श्रुत्वा बलं रघुपतेः परमापचिन्ताम् श्रुत्वा शुकार्यमवमृश्य जगामतीरे क्षेत्रं नदीनदपतेः श्रवणं धरित्र्याः मारीचमत्र तपसि प्रतिवर्तमानं भीतं शराद्रघुपतेर्नितरां ददर्श तेनार्थितः सपदि राघववञ्चनार्थं मारीच आह शरवेगममुष्य जानन् शक्यो न ते रघुवरेण हि विग्रहोऽत्र जानामि संस्पर्शमस्य शरस्य पूर्वम् इत्युक्तवन्तमथ रावण आह खड्गं निष्कृष्य हन्मि यदि मे न करोषि वाक्यम् तच्छुश्रुवान् भययुतोऽथ निसर्गतश्च पापो जगाम रघुवर्यसकाशमाशु सम्प्राप्य हैममृगतां बहुरत्नचित्रः सीता समीप उरुधा विचचार शीघ्रम् निर्दोषनित्यवरसंविदपि स्म देवी रक्षोवधाय जनमोहकृते तथाह देवे ममाशु परिगृह्य च देहि मे त्वं क्रीडामृगन्त्विति तयोदित एव रामः अन्वक्ससारः शरासनबाणपाणिर्मायामृगन्निशिचरन्निजघानजानन् तेनाहतः शरवरेण भृशं ममारविकृष्य लक्ष्मणमुरुव्यथया स पापः
श्रुत्वैव लक्ष्मणमचूचुददुग्रवाक्यैः सोऽप्यापरामपथमेव स चापबाणः यां यां परेश उरुधैव करोति लीलान् तां करोत्यनु तथैव रमापि देवी नैतावतास्य परमस्य तथा रमाया दोषोऽणुरप्यनुविचिन्त्य उरुप्रभूयत् क्वाज्ञानमापदपि मन्दकटाक्षमात्रात् सर्गस्थितिप्रलयसंसृतिमोक्षहेतोः देव्या हरेः किमु विडम्बनमात्रमेतद्विक्रीडतोः सुरनरादिवदेव तस्मात् देव्याः समीपमथ रावण आससादसादृश्यतामगमदप्यविषह्य शक्तिः सृष्ट्वात्मनः प्रतिकृतिं प्रययौ च शीघ्रं कैलासमर्चितपदान्यवसच्छिवाभ्याम् तस्यास्तु तां प्रतिकृतिं प्रविवेश शक्रो देव्याश्च सन्निधियुतां व्यवहारसिद्ध्यै आदाय तामथ ययौ रजनीचरेन्द्रो हत्वा जटायुषमुरुश्रमतो निरुद्धः मार्गे व्रजन्तमभियाय ततो हनूमान् संवारितो रविसुतेन च जानमानः दैवं तु कार्यमथ कीर्तिमभीप्समानो रामस्य नैनमहनद्वचनाद्धरेश्च प्राप्यैव राक्षस उतात्मपुरीं स तत्र सीताकृतिं प्रतिनिधाय ररक्ष चाथ रामोऽपि तत्तु विनिहत्य सुदुष्टरक्षः प्राप्याश्रमं स्वदयितान्न हि पश्यतीव अन्वेषमाण इव तञ्च ददर्श गृध्रं सीतां रिरक्षिषुमथो रिपुणा विशस्तम् मन्दात्मचेष्टममुनोक्तमरेश्च कर्म श्रुत्वा मृतं तमदहत् स्वगतिं तथादात् अन्यत्र चैव विचरन् सहितोऽनुजेन प्राप्तः करौ स सहसाथ कबन्धनाम्नः धातुर्वरादखिलजायिन उज्झितस्य मृत्योश्च वज्रपतनादतिकुञ्चितस्य छित्त्वास्य बाहुयुगलं सहितोऽनुजेन तं पूर्ववत् प्रतिविधाय सुरेन्द्रभृत्यं नाम्नादनुन्त्रिजटयैव पुराभिजातं गन्धर्वमाशु च ततोऽपि तदर्चितोगात् दृष्ट्वा तमेव शबरी परमं हरिं च ज्ञात्वा विवेशदहनं पुरतोऽस्य तस्यै प्रादात् स्वलोकमिममेव हि सा प्रतीक्ष्य पूर्वं मतङ्गवचनेन वनेऽत्र सा भूत् गत्वा ददर्श पवनात्मजमृष्यमूके सह्येकयेनमवगच्छति सम्यगीशम् देहेऽपि यत्र पवनोऽत्र हरिर्यतोऽसौ तत्रैव वायुरिति वेदवचः प्रसिद्धम् कस्मिन् वहन्त्विति तथैव हि सोऽवतारे तस्मात् स मारुतिकृते रविजं ररक्ष एवं स कृष्णतनुरर्जुनमप्यरक्षद्भीमार्थमेव तदरिं रविजन्निहत्य पूर्वं हि मारुतिमवापरवेः सुतो यन्तेनास्य वालिनमहन् रघुपः प्रतीपम् एवं सुराश्च पवनस्य वशे यतोतः सुग्रीवमत्र तु परत्र च शक्रसूनुम् सर्वे श्रिता हनुमतस्तदनुग्रहाय तत्रागमद्रघुपतिः सह लक्ष्मणेन यत्पादपङ्कजरजः शिरसा बिभर्ति श्रीरब्जजश्च गिरिशः सह लोकपालैः सर्वेश्वरस्य परमस्य हि सर्वशक्तेः किं तस्य शत्रुहनने कपयः सहायाः समागते तु राघवे प्लवङ्गमाः सूर्यजाः विपुप्लुवुर्भयार्दितान्यवारयच्च मारुतिः संस्थाप्याशु हरीन्द्राञ्जानन् विष्णोर्गुणाननन्तान् सह साक्षाद्ब्रह्मपिता सावित्येतेनास्य पादयोः पेते इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये श्रीरामचरिते हनुमद्दर्शनं नाम पञ्चमोऽध्यायः। श्रीमध्वेषार्पणमस्तु।